देवि सुरेश्वरी भगवति गङ्गे त्रिभुवनतारिणि तरलतरङ्गे शङ्करमौळिविहारिणि विमले मम मतिरास्तां तव पदकमले भगीरथि सुखदायिनि माता स्तव जलमहिमा निगमे ख्यातः नाहं जाने तव महिमानं पाहि कृपामयि मामज्ञानं हरिपदपाद्यतरङ्गिणि गङ्गे हिमविधुमुक्ता धवलतरङ्गे दूरीकुरु मम दुष्कृतिभारं कुरु कृपया भवसागरपारं तव जलममलं येन निपीतं परमपदं खलु तेन गृहीतं मातर्गङ्गे त्वयि यो भक्तः किल तं द्रष्टुं न हा पतितोद्धारिणि जाह्नविगङ्गे खण्डितगिरिवरमण्डितभङ्गे भीष्मजननिहे, मुनिवरकन्ये पतितनिवारिणि त्रिभुवनधन्ये कल्पलतामिव फलदां लोके नपतितसोके, न पतितशोके पारवारविहारिणि गङ्गे विमुखयुवती कृत तरलापाङ्गे तव चेन्मातः श्रोतः स्नातः पुनरपि जठरे स्वपि न जातः नरकनिवारिणि जाह्नवि गङ्गे कलुषविनाशिनि महिमोत्तुङ्गे पुनरसदङ्गे पुण्यतरङ्गे जय जय जाह्नवी करुणापाङ्गे इन्द्रमुकुटमणिराजितचरणे सुखदे भृत्य शरण्ये रोगं शोकं तापं पापं हरमे भगवति कुमति कलापं त्रिभुवनसारे वसुदाहारे त्वमसि गतिर्मम खलु संसारे अलकानन्दे परमानन्दे कुरुकरुणामयि कातरवन्द्ये तव तटनिकटे यस्य निवासः खलु वैकुण्ठे तस्य निवासः वरमिहनीरे मीनः किं वा तीरे शरटः क्षीणः अध वा स्तवनहि दूरे नृपतिकुलीनः भो भुवनेश्वरि पुण्ये धन्ये देवि द्रवमयि मुनिवरकन्ये गङ्गास्तवमिम अमलम् इत् पठति नरो यः स जयति सत्यं येषां हृदये गङ्गाभक्तिस्तेषां भवति सदा सुखमुक्तिः मधुराकान्ता पञ्चटिकाभिः परमा कलितललिताभिः गङ्गास्तोत्रमिदं भव सारं वाञ्छितफलदं विमलं सारं शङ्करसेवकशङ्कररचितं पठति सुखीस्तव इति च समाप्तः इति श्रीमद्शङ्कराचार्यकृतश्रीगङ्गास्तोत्रं सम्पूर्णम्